श्रीनारायणाष्टकम् वात्सल्याद् भयप्रदानसमया दार्तार्ति निर्वापणा दोदार्यादधशोणदाद्गणित श्रेयः पदप्रापणात् श्रेव्यः श्रीपतिरेक एव जगता मेते भवन साक्षिणः प्रह्लादस्य विभीषणस्य करिराट् पाञ्चाल्यहल्याध्रुवः प्रह्लादस्ति यदीश्वरो वदहरिः सर्वत्र मे दर्शय स्तम्भे चैवमति ब्रुवन्तुमसुरम् तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखैर्वात्सल्यमापादय नारतत्राणपरायणः स भगवान् नारायणो मे गतिः श्रीरामात्र विभीषणोऽयमनघो रक्षोभयादागतः सुग्रीवानय पालयेन मधुना पौलस्त्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवानारत नक्रग्रस्तपदं समुद्धकरं ब्रह्मादयो भोसुराः पाल्यन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भैषीरिति यस्य नक्रहनने चक्रायुधः श्रीधरः भो कृष्णाच्युत भो कृपालय हरे भो पाण्डवानां सखे क्वासि क्वासि सुयोधनादपहृतां भो रक्ष मातुराम् इत्युक्तो क्षयवस्त्रसम्भृततनुं यो पालयद्द्रौपदी यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनम् यन्नामामृतपूरकं च पिबतां संसारसन्तारकं पाषाणोऽपि यदङ्घ्रिपद्मरजसा शापान्मुनेर्मूर्छित पित्रा भ्रातरमुत्तमासनगतं चौत्तानपादिर्ध्रुवो दृष्ट्वा तत्समामारुरुक्षुर्धृतो मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासन आर्ता विषण्णाः स्थिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। श्रीकुरेशस्वामिविरचितं श्रीनारायणाष्टकम् श्रीनारायणाष्टकम् वात्सल्याद् भयप्रदानसमया दार्तार्ति निर्वापणा दोदार्यादधशोणदाद्गणित श्रेयः पदप्रापणात् श्रेव्यः श्रीपतिरेक एव जगता मेते भवन साक्षिणः प्रह्लादस्य विभीषणस्य करिराट् पाञ्चाल्यहल्याध्रुवः प्रह्लादस्ति यदीश्वरो वदहरिः सर्वत्र मे दर्शय स्तम्भे चैवमति ब्रुवन्तुमसुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखैर्वात्सल्यमापादय
नारतत्राणपरायणः स भगवान् नारायणो मे गतिः। श्रीरामात्रविभीषणोऽयमनघो रक्षोभयादागतः सुग्रीवानय पालयेन मधुना पौलस्त्यमेवागतम्। इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवानारत नक्रग्रस्तपदं समुद्धकरं ब्रह्मादयो भोसुराः पाल्यन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भैषीरिति यस्य नक्रहनने चक्रायुधः श्रीधरः। भो कृष्णाच्युत भो कृपालय हरे भो पाण्डवानां सखे क्वासि क्वासि सुयोधनादपहृतां भो रक्ष मातुराम्। इत्युक्तो क्षयवस्त्रसम्भृततनुं यो पालय द्रौपदी यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनम् यन्नामामृतपूरकं च पिबतां संसारसन्तारकं पाषाणोऽपि यदङ्घ्रिपद्मरजसा शापान्मुनेर्मूर्छित पित्रा भ्रातरमुत्तमासनगतं चौत्तानपादिर्ध्रुवो दृष्ट्वा तत्समामारुरुक्षुर्धृतो मात्रावमानं गतः। यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासन आर्ता विषण्णाः स्थिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। श्रीकूरे सस्वामिविरचितं श्रीनारायणाष्टकम्। श्रीनारायणाष्टकम् वात्सल्याद्भयप्रदानसमया दार्तार्ते निर्वापणा दौदार्यादधशोणदाद्गणित श्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगता मेते भवन् साक्षिणः प्रह्लादस्य विभीषणस्य करिराट् पाञ्चाल्यहल्याध्रुवः प्रह्लादस्ति यदीश्वरो वदहरिः सर्वत्र मे दर्शय स्तम्भे चैवमिति ब्रुवन्तुमसुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखैर्वात्सल्यमापादय नारतत्राणपरायणः स भगवान् नारायणो मे गतिः। श्रीरामात्रविभीषणोऽयमनघो रक्षोभयादागतः सुग्रीवानय पालयेन मधुना पौलस्त्यमेवागतम्। इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवानारत नक्रग्रस्तपदं समुद्धकरं ब्रह्मादयो भोसुराः पाल्यन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भैषीरिति यस्य नक्रहनने चक्रायुधः श्रीधरः। भो कृष्णाच्युत भो
कृपालय हरे भो पाण्डवानां सखे क्वासि क्वासि सुयोधनाद् पहृतां भो रक्ष मातुराम् इत्युक्तो क्षयवस्त्रसम्भृततनुं योपालय द्रौपदी यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनम् यन्नामामृतपूरकं च पिबतां संसारसन्तारकं पाषाणोऽपि यदङ्घ्रिपद्मरजसा शापान्मुनेर्मूर्छित पित्रा भ्रातरमुत्तमासनगतं चौत्तानपादिर्ध्रुवो दृष्ट्वा तत्समामारुरुक्षुर्धृतो मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासन आर्ता विषण्णाः स्थिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। श्रीकुरेशस्वामिविरचितं श्रीनारायणाष्टकम्। श्रीनारायणाष्टकम्। वात्सल्याद्भयप्रदानसमया दार्तार्ति निर्वापणा दौदार्यादधशोणदाद्गणित श्रेयः पदप्रापणात् श्रेव्यः श्रीपतिरेक एव जगता मेते भवन् साक्षिणः प्रह्लादस्य विभीषणस्य करिराट् पाञ्चाल्यहल्याध्रुवः प्रह्लादस्ति यदीश्वरो वदहरिः सर्वत्र मे दर्शय स्तम्भे चैवमति ब्रुवन्तुमसुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखैर्वात्सल्यमापादय नारतत्राणपरायणः स भगवान् नारायणो मे गतिः श्रीरामात्र विभीषणोऽयमनघो रक्षोभयादागतः सुग्रीवानयपालयेन मधुना पौलस्त्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवानारत नक्रग्रस्तपदं समुद्धकरं ब्रह्मादयो भोसुराः पाल्यन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भैषीरिति यस्य नक्रहनने चक्रायुधः श्रीधरः भो कृष्णाच्युत भो कृपालय हरे भो पाण्डवानां सखे क्वासि क्वासि सुयोधनाद् पहृतां भो रक्ष मातुराम् इत्युक्तो क्षयवस्त्रसम्भृततनुं योपालय द्रौपदी यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनम् यन्नामामृतपूरकं च पिबतां संसारसन्तारकं पाषाणोऽपि यदङ्घ्रिपद्मरजसा शापान्मुनेर्मूर्छित पित्रा भ्रातरमुत्तमासनगतं चौत्तानपादिर्ध्रुवो दृष्ट्वा तत्समामारुरुक्षुर्धृतो
मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासन आर्ता विषण्णाः स्थिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। श्रीकुरेशस्वामिविरचितं श्रीनारायणाष्टकम्। श्रीनारायणाष्टकम्। वात्सल्याद्भयप्रदानसमया दार्तार्ते निर्वापणा दौदार्यादधशोणदाद्गणित श्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगता मेते भवन् साक्षिणः प्रह्लादश्च विभीषणश्च करिराट् पाञ्चाल्यहल्याध्रुवः प्रह्लादस्ति यदीश्वरो वदहरिः सर्वत्र मे दर्शय स्तम्भे चैवमति ब्रुवन्तुमसुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखैर्वात्सल्यमापादय नारतत्राणपरायणः स भगवान् नारायणो मे गतिः। श्रीरामात्रविभीषणोऽयमनघो रक्षोभयादागतः सुग्रीवानय पालयेन मधुना पौलस्त्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवानार्त नक्रग्रस्तपदं समुद्धकरं ब्रह्मादयो भोसुराः पाल्यन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भैषीरिति यस्य नक्रहनने चक्रायुधः श्रीधरः। भो कृष्णाच्युत भो कृपालय हरे भो पाण्डवानां सखे क्वासि क्वासि सुयोधनादपहृतां भो रक्ष मातुराम् इत्युक्तोक्षयवस्त्रसम्भृततनुं यो पालय द्रौपदी यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनम् यन्नामामृतपूरकं च पिबतां संसारसन्तारकं पाषाणोऽपि यदङ्घ्रिपद्मरजसा शापान्मुनेर्मूर्छित पित्रा भ्रातरमुत्तमासनगतं चौत्तानपादिर्ध्रुवो दृष्ट्वा तत्समामारुरुक्षुर्धृतो मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासन आर्ता विषण्णाः स्थिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। श्रीकुरेशस्वामिविरचितं श्रीनारायणाष्टकम्। श्रीनारायणाष्टकम्। वात्सल्याद्भयप्रदानसमया दार्तार्ते निर्वापणा दौदार्यादधशोणदाद्गणित श्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगता
मे ते भवन् साक्षिणः प्रह्लादस्य विभीषणस्य करिराट् पाञ्चाल्यहल्याध्रुवः प्रह्लादस्ति यदीश्वरो वदहरिः सर्वत्र मे दर्शय स्तम्भे चैवमति ब्रुवन्तुमसुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखैर्वात्सल्यमापादय नारतत्राणपरायणः स भगवान् नारायणो मे गतिः श्रीरामात्र विभीषणोऽयमनघो रक्षोभयादागतः सुग्रीवानयपालयेन मधुना पौलस्त्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवानारत नक्रग्रस्तपदं समुद्धकरं ब्रह्मादयो भोसुराः पाल्यन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भैषीरिति यस्य नक्रहनने चक्रायुधः श्रीधरः भो कृष्णाच्युत भो कृपालय हरे भो पाण्डवानां सखे क्वासि क्वासि सुयोधनादपहृतां भो रक्ष मातुराम् इत्युक्तो क्षयवस्त्रसम्भृततनुं यो पालय द्रौपदी यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनम् यन्नामामृतपूरकं च पिबतां संसारसन्तारकं पाषाणोऽपि यदङ्घ्रिपद्मरजसा शापान्मुनेर्मूर्छित पित्रा भ्रातरमुत्तमासनगतं चौत्तानपादिर्ध्रुवो दृष्ट्वा तत्समामारुरुक्षुर्धृतो मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासन आर्ता विषण्णाः स्थिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। श्रीकुरेशस्वामिविरचितं श्रीनारायणाष्टकम्। श्रीनारायणाष्टकम् वात्सल्याद्भयप्रदानसमया दार्तार्ति निर्वापणा दौदार्यादधशोणदाद्गणित श्रेयः पदप्रापणात् श्रेव्यः श्रीपतिरेक एव जगता मे ते भवन् साक्षिणः प्रह्लादस्य विभीषणस्य करिराट् पाञ्चाल्यहल्याध्रुवः प्रह्लादस्ति यदीश्वरो वदहरिः सर्वत्र मे दर्शय स्तम्भे चैवमति ब्रुवन्तुमसुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखैर्वात्सल्यमापादय नारतत्राणपरायणः स भगवान् नारायणो मे गतिः श्रीरामात्र विभीषणोऽयमनघो रक्षोभयादागतः सुग्रीवानयपालयेन मधुना पौलस्त्यमेवागतम्
इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवानारत नक्रग्रस्तपदं समुद्धकरं ब्रह्मादयो भोसुराः पाल्यन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भैषीरिति यस्य नक्रहनने चक्रायुधः श्रीधरः भो कृष्णाच्युत भो कृपालय हरे भो पाण्डवानां सखे क्वासि क्वासि सुयोधनाद् पहृतां भो रक्ष मातुराम् इत्युक्तो क्षयवस्त्र संभृततनुं यो पालय द्रौपदी यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकं पाषाणोऽपि यदङ्घ्रिपद्मरजसा शापान्मुनेर्मूर्छित पित्रा भ्रातरमुत्तमासनगतं चौत्तानपादिर्ध्रुवो दृष्ट्वा तत्समामारुरुक्षुर्धृतो मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासन आर्ता विषण्णाः स्थिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। श्रीकुरेशस्वामिविरचितं श्रीनारायणाष्टकम्। श्रीनारायणाष्टकम्। वात्सल्याद् भयप्रदानसमया दार्तार्ति निर्वापणा दौदार्यादधशोणदाद् गणित श्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगता मेते भवन् साक्षिणः प्रह्लादस्य विभीषणस्य करिराट् पाञ्चाल्यहल्याध्रुवः प्रह्लादस्ति यदीश्वरो वदहरिः सर्वत्र मे दर्शय स्तम्भे चैवमति ब्रुवन्तुमसुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखैर्वात्सल्यमापादय नारतत्राणपरायणः स भगवान् नारायणो मे गतिः। श्रीरामात्र विभीषणोऽयमनघो रक्षोभयादागतः सुग्रीवानय पालयेन मधुना पौलस्त्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवानारत नक्रग्रस्तपदं समुद्धकरं ब्रह्मादयो भोसुराः पाल्यन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भैषीरिति यस्य नक्रहनने चक्रायुधः श्रीधरः भो कृष्णाच्युत भो कृपालय हरे भो पाण्डवानां सखे क्वासि क्वासि सुयोधनाद् पहृतां भो रक्ष मातुराम् इत्युक्तो क्षयवस्त्र संभृततनुं यो पालय द्रौपदी
यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकं पाषाणोऽपि यदङ्घ्रिपद्मरजसा शापान्मुनेर्मूर्छित पित्रा भ्रातरमुत्तमासनगतं चौत्तानपादिर्ध्रुवो दृष्ट्वा तत्समामारुरुक्षुर्धृतो मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासन आर्ता विषण्णाः स्थिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। श्रीकुरेशस्वामिविरचितं श्रीनारायणाष्टकम्। श्रीनारायणाष्टकम्। वात्सल्याद्भयप्रदानसमया दार्तार्ति निर्वापणा दौदार्यादधशोणदाद्गणित श्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगता मेते भवन् साक्षिणः प्रह्लादस्य विभीषणस्य करिराट् पाञ्चाल्यहल्याध्रुवः प्रह्लादस्ति यदीश्वरो वदहरिः सर्वत्र मे दर्शय स्तम्भे चैवमतिब्रुवन्तुमसुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखैर्वात्सल्यमापादय नारतत्राणपरायणः स भगवान् नारायणो मे गतिः। श्रीरामात्र विभीषणोऽयमनघो रक्षोभयादागतः सुग्रीवानय पालयेन मधुना पौलस्त्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवानारत नक्रग्रस्तपदं समुद्धकरं ब्रह्मादयो भोसुराः पाल्यन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भैषीरिति यस्य नक्रहनने चक्रायुधः श्रीधरः भो कृष्णाच्युत भो कृपालय हरे भो पाण्डवानां सखे क्वासि क्वासि सुयोधनादपहृतां भो रक्ष मातुराम् इत्युक्तो क्षयवस्त्रसम्भृततनुं यो पालय द्रौपदी यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकं पाषाणोऽपि यदङ्घ्रिपद्मरजसा शापान्मुनेर्मूर्छित पित्रा भ्रातरमुत्तमासनगतं चौत्तानपादिर्ध्रुवो दृष्ट्वा तत्समामारुरुक्षुर्धृतो मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासन आर्ता विषण्णाः स्थिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायणशब्दमात्रं
विमुक्तदुःखाः सुखिनो भवन्ति। श्रीकूरेसस्वामिविरचितं श्रीनारायणाष्टकम्। श्रीनारायणाष्टकम्। वात्सल्याद्भयप्रदानसमया दार्तार्ति निर्वापणा दौदार्यादधशोणदाद्गणित श्रेयः पदप्रापणात्। सेव्यः श्रीपतिरेक एव जगता मेते भवन् साक्षिणः। प्रह्लादस्य विभीषणस्य करिराट् पाञ्चाल्यहल्याध्रुवः। प्रह्लादस्ति यदीश्वरो वदहरिः सर्वत्र मे दर्शय। स्तम्भे चैवमति ब्रुवन्तुमसुरं तत्राविरासीद्धरिः। वक्षस्तस्य विदारयन्निजनखैर्वात्सल्यमापादय। नारतत्राणपरायणः स भगवान् नारायणो मे गतिः। श्रीरामात्र विभीषणोऽयमनघो रक्षोभयादागतः। सुग्रीवानय पालयेन मधुना पौलस्त्यमेवागतम्। इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवानारत। नक्रग्रस्तपदं समुद्धकरं ब्रह्मादयो भोसुराः। पाल्यन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः। मा भैषीरिति यस्य नक्रहनने चक्रायुधः श्रीधरः। भो कृष्णाच्युत भो कृपालय हरे। भो पाण्डवानां सखे क्वासि क्वासि सुयोधनादपहृतां। भो रक्ष मातुराम्। इत्युक्तो क्षयवस्त्रसम्भृततनुं यो पालय द्रौपदी। यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनम्। यन्नामामृतपूरकं च पिबतां संसारसन्तारकं। पाषाणोऽपि यदङ्घ्रिपद्मरजसा शापान्मुनेर्मूर्छित। पित्रा भ्रातरमुत्तमासनगतं चौत्तानपादिर्ध्रुवो। दृष्ट्वा तत्समामारुरुक्षुर्धृतो मात्रावमानं गतः। यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासन। आर्ता विषण्णाः स्थिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः। संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। श्रीकूरेसस्वामिविरचितं श्रीनारायणाष्टकम्। श्रीनारायणाष्टकम्। वात्सल्याद्भयप्रदानसमया दार्तार्ति निर्वापणा दौदार्यादधशोणदाद्गणित श्रेयः पदप्रापणात्। सेव्यः श्रीपतिरेक एव जगता मेते भवन् साक्षिणः। प्रह्लादस्य विभीषणस्य करिराट् पाञ्चाल्यहल्याध्रुवः। प्रह्लादस्ति यदीश्वरो वदहरिः सर्वत्र मे दर्शय। स्तम्भे चैवमति ब्रुवन्तुमसुरं
तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखैर्वात्सल्यमापादय नारतत्राणपरायणः स भगवान् नारायणो मे गतिः। श्रीरामात्रविभीषणोऽयमनघो रक्षोभयादागतः सुग्रीवानयपालयेन मधुना पौलस्त्यमेवागतम्। इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवानारत नक्रग्रस्तपदं समुद्धकरं ब्रह्मादयो भोसुराः पाल्यन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भैषीरिति यस्य नक्रहनने चक्रायुधः श्रीधरः। भो कृष्णाच्युत भो कृपालय हरे भो पाण्डवानां सखे क्वासि क्वासि सुयोधनादपहृतां भो रक्ष मातुराम्। इत्युक्तोक्षयवस्त्रसम्भृततनुं यो पालय द्रौपदी यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनम् यन्नामामृतपूरकं च पिबतां संसारसन्तारकं पाषाणोऽपि यदङ्घ्रिपद्मरजसा शापान्मुनेर्मूर्छित पित्रा भ्रातरमुत्तमासनगतं चौत्तानपादिर्ध्रुवो दृष्ट्वा तत्समामारुरुक्षुर्धृतो मात्रावमानं गतः। यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासन आर्ता विषण्णाः स्थिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। श्रीकुरेशस्वामिविरचितं श्रीनारायणाष्टकम्। श्रीनारायणाष्टकम्। वात्सल्याद्भयप्रदानसमया दार्तार्ति निर्वापणा दौदार्यादधशोणदाद्गणित श्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगता मेते भवन् साक्षिणः प्रह्लादस्य विभीषणस्य करिराट् पाञ्चाल्यहल्याध्रुवः प्रह्लादस्ति यदीश्वरो वदहरिः सर्वत्र मे दर्शय स्तम्भे चैवमति ब्रुवन्तुमसुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखैर्वात्सल्यमापादय नारतत्राणपरायणः स भगवान् नारायणो मे गतिः। श्रीरामात्रविभीषणोऽयमनघो रक्षोभयादागतः सुग्रीवानयपालयेन मधुना पौलस्त्यमेवागतम्। इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवानारत नक्रग्रस्तपदं समुद्धकरं ब्रह्मादयो भोसुराः पाल्यन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः
मा भैषीरिति यस्य नक्रहनने चक्रायुधः श्रीधरः भो कृष्णाच्युत भो कृपालय हरे भो पाण्डवानां सखे क्वासि क्वासि सुयोधनाद पहृतां भो रक्ष मातुराम् इत्युक्तो क्षयवस्त्र संभृततनुं यो पालय द्रौपदी यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनम् यन्नामामृतपूरकं च पिबतां संसारसन्तारकं पाषाणोऽपि यदङ्घ्रिपद्मरजसा शापान्मुनेर्मूर्छित पित्रा भ्रातरमुत्तमासनगतं चौत्तानपादिर्ध्रुवो दृष्ट्वा तत्समामारुरुक्षुर्धृतो मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासन आर्ता विषण्णाः स्थिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। श्रीकुरेशस्वामिविरचितं श्रीनारायणाष्टकम्। श्रीनारायणाष्टकम्। वात्सल्याद् भयप्रदानसमया दार्तार्ति निर्वापणा दौदार्यादधशोणदाद्गणित श्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगता मेते भवन् साक्षिणः प्रह्लादस्य विभीषणस्य करिराट् पाञ्चाल्यहल्याध्रुवः प्रह्लादस्ति यदीश्वरो वदहरिः सर्वत्र मे दर्शय स्तम्भे चैवमति ब्रुवन्तुमसुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखैर्वात्सल्यमापादय नारतत्राणपरायणः स भगवान् नारायणो मे गतिः श्रीरामात्र विभीषणोऽयमनघो रक्षोभयादागतः सुग्रीवानय पालयेन मधुना पौलस्त्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवानारत नक्रग्रस्तपदं समुद्धकरं ब्रह्मादयो भोसुराः पाल्यन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भैषीरिति यस्य नक्रहनने चक्रायुधः श्रीधरः भो कृष्णाच्युत भो कृपालय हरे भो पाण्डवानां सखे क्वासि क्वासि सुयोधनाद पहृतां भो रक्ष मातुराम् इत्युक्तो क्षयवस्त्र संभृततनुं यो पालय द्रौपदी यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनम् यन्नामामृतपूरकं च पिबतां संसारसन्तारकं पाषाणोऽपि यदङ्घ्रिपद्मरजसा शापान्मुनेर्मूर्छित
पित्रा भ्रातरमुत्तमासनगतं चौत्तानपादिर्ध्रुवो दृष्ट्वा तत्समामारुरुक्षुर्धृतो मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमादृशिंहासन आर्ता विषण्णाः स्थिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। श्रीकूरेशस्वामिविरचितं श्रीनारायणाष्टकम्।